गणेशाय नमः। श्री वैद्यनाथो विजयते। करोतु सा नः शुभहेतुरीश्वरी, शुभानि भद्राणि विहन्तु चापदः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपति महानुभावानाम् आदेशम् अनुसृत्य पुनश्च प्रोफेसर दिलीप कुमार झा सीसीडीसी महोदयानां निर्देशमधिगम्य श्री रावणेश्वर संस्कृत महाविद्यालयस्य प्रभारी प्रधानाचार्यः देवर्षिनाथ पाण्डेयोः मधुना निर्देशमनुसृत्य ग्रीष्मावकाशानन्तरम् ऑनलाइन कक्षा संचालनक्रमे साम्प्रतं समुपस्थितः। तत्र अध्यापनक्रमे इदं ध्यातव्यं यद् अद्य शास्त्री कक्षाया पाठ्यग्रन्थत्वेन महाकवि बाणभट्ट विरचित कादम्बरी नामकः ग्रन्थः वर्तते। कादम्बरीमधिकृत्य एव इदानीं पाठारम्भः मया विधीयते। अद्य पाठक्रमे अध्यापनक्रमे तत्र अयं प्रसङ्गः वर्तते यत् कादम्बरी कथामुखे राज्ञः शूद्रकस्य वर्णनमस्ति। तत्र राज्ञः शूद्रकस्य किं वैशिष्ट्यं, राजा शूद्रकः कीदृशः भूपतिः आसीत् इत्यत्र वर्णितं विद्यते ग्रन्थे। तत्र क्रमे कथ्यते आसीदशेष नरपतिशिरः समभ्यर्चित शासनः पाकशासन इवापरः चतुर्दधि माला मेखलाया भुवो भर्ता प्रतापानुरागावनत समस्त सामंत चक्रवर्ती लक्षणोपेतः। अत्र प्रसंगे अत्र गद्यखंड प्रसंगे प्रथमं तावत् प्रसंगः विलिख्यते। किमपि गद्यखंडं यदि परीक्षायां पृच्छ्यते तदानीं तु तत्र सर्वप्रथमं कः प्रसंगः इत्येव तत्र उपस्थापनीयः। प्रसंगोपस्थापनं सर्वत्र एव अपेक्षते। तत्र इदं ज्ञातव्यं यत् सर्वप्रथमम् इदमेव लिखितव्यं यत् इदं गद्यखण्डं गद्यं वा इदं महाकवि बाणभट्ट विरचित कादम्बरी ग्रन्थस्य कथामुखात् समुद्धृतम्। अस्मिन् गद्ये महाकवि बाणभट्टः राज्ञः शूद्रकस्य वर्णनं कृतवान्। तत्र तदनन्तरं तत्र व्याख्याक्रमे गद्यखण्डस्य यथा अशेषाणाम् आसीदशेष नरपतिशिरः समभ्यर्चित शासनः इदमेव उक्तम्। अशेषाणां समेषां सम्पूर्णानां नरपतीनां राज्ञां भूपतीनां
शिरोभिः उत्तमांगे मस्तकैः समभ्यर्चितं सादरं स्वीकृतं सादरम अंगीकृतं शासनम आदेशः जस्य तथाभूतः तथा च अपरः अन्यः पाकशासनः इंद्रः मघवा इव यथा चतुर्णाम उदधीनां चतुसमुद्राणां चतुर्णाम सागराणां मालाश्रेणिः सैव मेखला कांची सीमा च तादृश्याः पृथिव्याः अयं राजा शूद्रकः भर्ता नायकः स्वामी वर्तते। एवं प्रकारेण अग्रे महाकवि कथयति यत् प्रतापेन कोशदण्डजेन तेजसा प्रतापेन तेजसा स्वकीय तेजसा अनुरागेन स्नेहेन अवनतं नम्रीभूतं विनम्रीभूतं समस्तं संपूर्णम् अशेषं सामन्तचक्रं राजमण्डलं यस्य तथाभूतः चक्रवर्तिनः सार्वभौमस्य राज्ञः लक्षणे चिह्ने लक्षणे लक्षणं नाम चिह्नं तैः लक्षणैः चिह्नैः उपेतः युक्तः। कहने का तात्पर्य है यहाँ पर शूद्र का वर्णन करते हुए कविकुल शिरोमणि बाणभट्ट कहते हैं राजा शूद्र का वर्णन करते हुए कि इंद्र के समान पाक शासन इंद्र पाक शासन इंद्र को कहा गया है। तो इंद्र के समान शूद्रक नाम का एक राजा था जिसकी आज्ञा को समस्त राज समुदाय सिर झुकाकर आदर के साथ स्वीकार करते थे। वह चारों समुद्रों रूपी माला मेखला से परिवेष्टित संपूर्ण पृथ्वी का स्वामी था। पराक्रम और अनुराग के कारण समस्त राजमंडल उसके वशीभूत हो गया था। उसमें चक्रवर्ती राजा के समस्त शंख चक्र पद्मादि समस्त लक्षण दृष्टिगोचर होते थे। चक्रवर्ती लक्षणोपेतः तत्र कर्मे उक्तं महाकविना बाणभट्टेन चक्रवर्ती लक्षणोपेतः अर्थात राज्ञः चक्रवर्तिनः यानि लक्षणानि भवन्ति तानि सर्वाणि एव लक्षणानि तस्मिन् शूद्रके आसन्। तानि सर्वाणि एव लक्षणानि तस्मिन् शूद्रके नृपे भूपतौ आसन्। अग्रे च महाकवि कथयति वर्णयति चक्रधर इव करकमलोपलक्ष्यमाण शंखचक्रलांछनः हर इव जितमन्मथः गुह इव अप्रतिहत शक्तिः कमलयोनिरिव विमानीकृत राजहंसमण्डलः जलधिरिव लक्ष्मी प्रसूतिः। अत्र व्याख्याक्रमे इदं ज्ञातव्यं यत् चक्रम अलातकम चक्रम अलातकम धरती इति चक्रधरः विष्णुः कथनस्य अयम् अभिप्रायः यत् राजा शूद्रकः विष्णुरिव तदिव विष्णुरिव करकमले पाणिपद्मतले उपलक्ष्यमानं दृश्यमानं शंखचक्रलांछनं शंखचक्रचिह्नं यस्य तथाभूतः हरति पापं जः स हरः महादेव तदिव जितः पराभूतः मन्मथः कंदर्पः मदनः कामः येन तथोक्तः एकत्र तृतीय लोचनेन अपरत्र राजपक्षे सौंदर्येण ज्ञातव्यं
गुह कार्तिकेयः तदिव अप्रतिहता न कुंठिता शक्ति प्रभावोत्साह मंत्रजनितं सामर्थ्यम आयुध विशेषश्च जस्य तथोक्तः कमलयोनिः ब्रह्मा तदिव येन तथा भूतः ब्रह्मा विमानीकृतः तिरस्कृतः राजहंसानाम् अत्युच्च महीपतीनां मंडलं समूहः येन तथोक्तः शूद्रकः जलधिः समुद्रः तदिव लक्ष्म्याः रमायाः प्रसूतिः उत्पत्तिस्थानम् आसीत्। लक्ष्म्याः धनसम्पत्त्याः प्रसूतिः उद्भवस्थानम् उत्पत्तिस्थानम् नीतिचातुर्जात शूद्रकः आसीत्। कथनस्य अत्र अयमभिप्रायः यत् स राजा शूद्रकः चक्रपाणिः विष्णुरिव आसीत्। कथञ्च यथा विष्णोः करकमले वा लक्ष्मीपतेः करकमले यथा शंखचक्रादि चिह्नानि दृश्यन्ते आसन् विद्यन्ते वा तथैव राज्ञः दिलीपस्य अपि करकमले विष्णोरिव शंखचक्रादि चिह्नानि आसन्। एवं प्रकारेण स राजा शूद्रकः भगवान् शंकरः इव कामविजयी भगवता शंकरेण यथा मन्मथः पराभूतः तथैव अयमपि राजा शूद्रकः मन्मथं पराजितवान्, कामं पराजितवान्। राजा शूद्रक काम विजयी थी। एवं प्रकारेण कार्तिकेय इव अप्रतिहत शक्ति ब्रह्मा ने जैसे राजहंसों को अपना विमान यानी अर्थात वाहन बनाया था तथैव यथा ब्रह्मा राजहंसम विमान रूपेण वाहन रूपेण प्रयोगं कृतवान् तथैव अयं राजा शूद्रकोऽपि तदानीं राज्ञः विगतमानान् कृतवान्। अयं राजा शूद्रकः एवमेव यथा समुद्रः लक्ष्म्याः उत्पत्तिस्थानं विद्यते तथैव राजा शूद्रकोऽपि नीतिचातुर्जात धनसम्पत्त्याः धनस्य उत्पत्तिस्थानम् आसीत्।